हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम् आवह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषाणः अस्य पूर्वामृतमध्यामस्तिनादप्रमोदिनीं श्रियं देवीमुपक्वये श्रीर्मा देवी जुषदाम् कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं दयन्ते पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रियं चन्द्रां प्रभासां निशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये मे नासिकां तं वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तवृक्षोऽधिबिल्वः तस्य फलानि तपसा नुदन्तो मायान्त